नमः। श्रीवेदपुरुषाय नमः। श्रीगुरुचरणकमलेभ्यो नमः। वागीसाद्यः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृत्कृत्वा स्तुत्यं नमामि गजाननम्। वागर्थाविसंपृक्तौ वागर्थप्रतिपत्तये जगतः पितरो वन्दे पार्वती परमेश्वरौ। सिन्दूरारुणविग्रहां प्रणयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीं मापेदवक्षोरुहां पाणिभ्यां परिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नगणस्तरक्तचरणां ध्यायेत्परामम्बिकाम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। वंशी विभूषितकरान् विश्वेशं माधवं मुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानी मणिकर्णिकाम्। अतुलितवर्धामं हेमशैलाभदेहं तनुजवनकृशानं ज्ञानिनामाग्रगण्यम् सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं मातुजातं नमामि। गङ्गातरङ्गरमणीयं